अथातो रसभेदीयमध्यायं व्याख्यास्यामः। इति हस्माहुरात्रेयादयो महर्षयः। क्ष्माम्भोग्निक्ष्माम्बुतेजः वाय्वग्न्यनिलगोनिलैः द्वयोल्बणैः क्रमाद्भूतैः मधुरादिरसोद्भवः क्ष्माम्भोग्निक्ष्माम्बुतेजः वाय्वग्न्यनिलगोनिलैः द्वयोल्बणैः क्रमाद्भूतैर्मधुरादिरसोद्भवः द्वयोल्बणैः क्रमाद्भूतैर्मधुरादिरसोद्भवः क्ष्माम्भोग्निक्ष्माम्बुतेजः वाय्वग्न्यनिलगोनिलैः द्वयोल्बणैः क्रमाद्भूतैर्मधुरादिरसोद्भवः तेषां विद्याद्रसंस्वादुं यो वक्त्रमनुलिम्पति आस्वाद्यमानो देहस्य ह्लादनोक्षप्रसादनः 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 प्रियः पिपीलिकादीनाम् अम्लः क्षालयते मुखम् हर्षणो रोमदन्तानाम् अक्षिभ्रुवनिकोचनः प्रियः पिपीलिकादीनाम् अम्लः क्षालयते मुखम् हर्षणो रोमदन्तानामक्षिभ्रुवनिकोचनः प्रियः पिपीलिकादीनाम् अम्लः क्षालयते मुखम् हर्षणो रोमदन्तानामक्षिभ्रुवनिकोचनः प्रियः पिपीलिकादीनाम् अम्लः क्षालयते मुखम् हर्षणो रोमदन्तानामक्षिभ्रुवनिकोचनः लवणस्यन्दयत्यास्यम् कपोलगलदाहकृत तिक्तो विशदयत्यास्यम् रसनं प्रतिहन्ति च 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 उद्वेजयति जिह्वाग्रम् कुर्वं स्तिमिचिमां कटुः श्रावयत्यक्षिणासास्यम् कपोलौ दहतीव च उद्वेजयति जिह्वाग्रम् कुर्वं स्तिमिचिमां कटुः श्रावयत्यक्षिणासास्यम् कपोलौ दहतीव च उद्वेजयति जिह्वाग्रम् कुर्वं स्तिमिचिमां कटुः
श्रावयत्यक्षिणा सास्यं कपोलौ दहतीव च उद्वेजयति जिह्वाग्रं कुर्वंश्चिमिचिमां कटुः श्रावयत्यक्षिणा सास्यं कपोलौ दहतीव च कषायो जडयेज्जिह्वां कण्ठस्रोतो विबन्धकृत रसानामिति रूपाणि कर्माणि मधुरो रसः कषायो जडयेज्जिह्वां कण्ठस्रोतो विबन्धकृत रसानामिति रूपाणि कर्माणि मधुरो रसः कषायो जडयेज्जिह्वां कण्ठस्रोतो विबन्धकृत रसानामिति रूपाणि कर्माणि मधुरो रसः कषायो जडयेज्जिह्वां कण्ठस्रोतो विबन्धकृत रसानामिति रूपाणि कर्माणि मधुरो रसः आजन्मसात्म्यात् कुरुते धातूनां प्रबलं बलम् बालवृद्धक्षतक्षीण वर्णकेशेन्द्रियौजसाम् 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 प्रशस्तो ब्रह्मणः कण्ठ्यः स्तन्यसन्धानकृद्गुरुः आयुष्यो जीवनस्निग्धः पित्तानिलविशापहः प्रशस्तो ब्रह्मणः कण्ठ्यस्तन्यसन्धानकृद्गुरुः आयुष्यो जीवनस्निग्धः पित्तानिलविशापहः प्रशस्तो ब्रह्मणः कण्ठ्यस्तन्यसन्धानकृद्गुरुः आयुष्यो जीवनस्निग्धः पित्तानिलविशापहः प्रशस्तो ब्रह्मणः कण्ठ्यस्तन्यसन्धानकृद्गुरुः आयुष्यो जीवनस्निग्धः पित्तानिलविशापहः कुरुतेत्युपयोगेन समेदश्लेष्मजान् गदान् स्थौल्याग्निसादसन्न्यास मेहगण्डार्बुदादिकान् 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 अम्लोऽग्निदीप्तिकृत्स्निग्धः हृद्यः पाचनरोचनः उष्णवीर्यो हिमस्पर्शः प्रीणनः क्लेदनो लघुः अम्लोऽग्निदीप्तिकृत्स्निग्धो हृद्यः पाचनरोचनः उष्णवीर्यो हिमस्पर्शः प्रीणनः क्लेदनो लघुः
उष्णवीर्यो हिमस्पर्शः प्रीणनः क्लेदनो लघुः अम्लोऽग्निदीप्तिकृत्स्निग्धो हृद्यः पाचनरोचनः उष्णवीर्यो हिमस्पर्शः प्रीणनः क्लेदनो लघुः अम्लोऽग्निदीप्तिकृत्स्निग्धो हृद्यः पाचनरोचनः उष्णवीर्यो हिमस्पर्शः प्रीणनः क्लेदनो लघुः करोति कफपित्तास्रम् मूढवातानुलोमनः सोऽत्यभ्यस्तस्तनोः कुर्यात् शैथिल्यं तिमिरं भ्रमम् करोति कफपित्तास्रं मूढवातानुलोमनः सोऽत्यभ्यस्तस्तनोः कुर्यात् शैथिल्यं तिमिरं भ्रमम् करोति कफपित्तास्रं मूढवातानुलोमनः सोऽत्यभ्यस्तस्तनोः कुर्यात् शैथिल्यं तिमिरं भ्रमम् करोति कफपित्तास्रं मूढवातानुलोमनः सोऽत्यभ्यस्तस्तनोः कुर्यात् शैथिल्यं तिमिरं भ्रमम् कण्डुपाण्डुत्वविसर्प शोभविस्फोटतृज्वरान् कण्डुपाण्डुत्वविसर्पशोभविस्फोटतृज्वरान् लवणस्तम्भसङ्घात बन्धविद्मापनोऽग्निकृत स्नेहनस्वेदनस्तीक्ष्णः रोचनश्छेदभेदकृत लवणस्तम्भसङ्घात बन्धविद्मापनोऽग्निकृत स्नेहनस्वेदनस्तीक्ष्णो रोचनश्छेदभेदकृत सोऽतियुक्तोऽस्रपवनम् हलतिं पलितं वलिं त्रिट्कुष्ठविषवीसर्पान् जनयेत्क्षपयेद्बलम् सोऽतियुक्तोऽस्रपवनं खलतिं पलितं वलिं त्रिट्कुष्ठविषवीसर्पान् जनयेत्क्षपयेद्बलम् सोऽतियुक्तोऽस्रपवनं खलतिं पलितं वलिं त्रिट्कुष्ठविषवीसर्पान् जनयेत्क्षपयेद्बलम् सोऽतियुक्तोऽस्रपवनं खलतिं पलितं वलिं त्रिट्कुष्ठविषवीसर्पान् जनयेत्क्षपयेद्बलम् तिक्तस्वयमरोचिष्णुः अरुचिं कृमितृद्विषम् कुष्ठमूर्च्छाज्वरोत्क्लेश दाहपित्तकफाञ्जयेत् तिक्तस्वयमरोचिष्णुररुचिं कृमितृद्विषम् कुष्ठमूर्च्छाज्वरोत्क्लेशदाहपित्तकफाञ्जयेत् तिक्तस्वयमरोचिष्णुररुचिं कृमितृद्विषम् कुष्ठमूर्च्छाज्वरोत्क्लेशदाहपित्तकफाञ्जयेत् तिक्तस्वयमरोचिष्णुररुचिं कृमितृद्विषम् कुष्ठमूर्च्छाज्वरोत्क्लेशदाहपित्तकफाञ्जयेत् क्लेदमेदो वसामज्ज शकृन्मूत्रोपशोषणः लघुर्मेध्यो हिमो रूक्षः स्तन्यकण्ठविशोधनः क्लेदमेदो वसामज्ज शकृन्मूत्रोपशोषणः लघुर्मेध्यो
लघुर्मेध्यो हिमोरूक्षस्तन्यकण्ठविशोधनः क्लेदमेदो वसामज्जशकृन्मूत्रोपशोषणः लघुर्मेध्यो हिमोरूक्षस्तन्यकण्ठविशोधनः क्लेदमेदो वसामज्जशकृन्मूत्रोपशोषणः लघुर्मेध्यो हिमोरूक्षस्तन्यकण्ठविशोधनः धातुक्षयानिलव्याधीन् अतियोगात् करोति सः धातुक्षयानिलव्याधीन् अतियोगात् करोति सः धातुक्षयानिलव्याधीन् अतियोगात् करोति सः कटुर्गलामयो दर्द कुष्ठालसकशोभजित व्रणावसादनस्नेह मेदः क्लेदोपशोषणः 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 दीपनः पाचनोरुच्यः शोधनोन्नस्य शोषणः छिनत्ति बन्धान् स्रोतांसि विवृणोति कफापहः दीपनः पाचनोरुच्यः शोधनोन्नस्य शोषणः छिनत्ति बन्धान् स्रोतांसि विवृणोति कफापहः दीपनः पाचनोरुच्यः शोधनोन्नस्य शोषणः छिनत्ति बन्धान् स्रोतांसि विवृणोति कफापहः दीपनः पाचनोरुच्यः शोधनोन्नस्य शोषणः छिनत्ति बन्धान् स्रोतांसि विवृणोति कफापहः कुरुते सोऽति योगेन तृष्णां शुक्रबलक्षयम् मूर्च्छामाकुञ्चनं कम्पं कटिपृष्ठादिषु व्यथाम् कुरुते सोऽति योगेन तृष्णां शुक्रबलक्षयम् मूर्च्छामाकुञ्चनं कम्पं कटिपृष्ठादिषु व्यथाम् कुरुते सोऽति योगेन तृष्णां शुक्रबलक्षयम् मूर्च्छामाकुञ्चनं कम्पं कटिपृष्ठादिषु व्यथाम् कुरुते सोऽति योगेन तृष्णां शुक्रबलक्षयम् मूर्च्छामाकुञ्चनं कम्पं कटिपृष्ठादिषु व्यथाम् कषायः पित्तकफः गुरुरस्रविशोधनः पीडनोरोपणः क्लेदमेदो विशोषणः कषायः पित्तकफः गुरुरस्रविशोधनः पीडनोरोपणशीतः क्लेदमेदो विशोषणः कषायः पित्तकफः गुरुरस्रविशोधनः पीडनोरोपणशीतः क्लेदमेदो विशोषणः कषायः पित्तकफः गुरुरस्रविशोधनः पीडनोरोपणशीतः क्लेदमेदो विशोषणः आमसंस्तम्भनो ग्राही
रूक्षोऽतित्वक्प्रसादनः रूक्षोऽतित्वक्प्रसादनः करोति शीलितः सोऽति विष्टम्भाध्मानहृद्रुजः आमसंस्तम्भनो ग्राही रूक्षोऽतित्वक्प्रसादनः करोति शीलितः सोऽति विष्टम्भाध्मानहृद्रुजः आमसंस्तम्भनो ग्राही रूक्षोऽतित्वक्प्रसादनः करोति शीलितः सोऽति विष्टम्भाध्मानहृद्रुजः आमसंस्तम्भनो ग्राही रूक्षोऽतित्वक्प्रसादनः करोति शीलितः सोऽति विष्टम्भाध्मानहृद्रुजः त्रिट्कार्ष्यपौरुषभ्रंश स्रोतोरोधमलग्रहान् त्रिट्कार्ष्यपौरुषभ्रंश स्रोतोरोधमलग्रहान् घृतहेमगुडाक्षोड मोचचोचपरूषकम् अभीरुवीरापनस राजादनबलात्रयम् घृतहेमगुडाक्षोडमोचचोचपरूषकम् अभीरुवीरापनस राजादनबलात्रयम् घृतहेमगुडाक्षोडमोचचोचपरूषकम् अभीरुवीरापनस राजादनबलात्रयम् घृतहेमगुडाक्षोडमोचचोचपरूषकम् अभीरुवीरापनस राजादनबलात्रयम् मेदे च तस्रः पर्णिन्यः जीवन्ति जीवकर्षभौ मधुकं बिम्बी विदारी श्रावणीयुगम् मेदे च तस्रः पर्णिन्यो जीवन्ति जीवकर्षभौ मधुकं बिम्बी विदारी श्रावणीयुगम् मेदे च तस्रः पर्णिन्यो जीवन्ति जीवकर्षभौ मधुकं बिम्बी विदारी श्रावणीयुगम् मेदे च तस्रः पर्णिन्यो जीवन्ति जीवकर्षभौ मधुकं बिम्बी विदारी श्रावणीयुगम् क्षीरशुक्ला तु गाक्षीरी क्षीरिण्यौ काश्मरी सहे क्षीरेक्षुगोक्षुरक्षौद्र द्राक्षादिर्मधुरो गणः क्षीरशुक्ला तु गाक्षीरी क्षीरिण्यौ काश्मरी सहे क्षीरेक्षुगोक्षुरक्षौद्र द्राक्षादिर्मधुरो गणः क्षीरशुक्ला तु गाक्षीरी क्षीरिण्यौ काश्मरी सहे क्षीरेक्षुगोक्षुरक्षौद्र द्राक्षादिर्मधुरो गणः क्षीरशुक्ला तु गाक्षीरी क्षीरिण्यौ काश्मरी सहे क्षीरेक्षुगोक्षुरक्षौद्र द्राक्षादिर्मधुरो गणः अम्लोधात्री फलाम्लीका मातुलुङ्गाम्लवेतसम् दाडिमं रजतं तक्रं शुक्रं पालेवतं दधि अम्लोधात्री फलाम्लीका मातुलुङ्गाम्लवेतसम्
अम्लोधात्रीफलाम्लीका मातुलुङ्गाम्लवेतसम् दाडिमं रजतं तक्रं चुक्रं पालेवतं दधि दाडिमं रजतं तक्रं चुक्रं पालेवतं दधि अम्लोधात्रीफलाम्लीका मातुलुङ्गाम्लवेतसम् दाडिमं रजतं तक्रं चुक्रं पालेवतं दधि अम्लोधात्रीफलाम्लीका मातुलुङ्गाम्लवेतसम् दाडिमं रजतं तक्रं चुक्रं पालेवतं दधि आम्रमाम्रातकं भव्यम् आम्रमाम्रातकं भव्यं कपित्थं करमर्दकम् कपित्थं करमर्दकम् आम्रमाम्रातकं भव्यं कपित्थं करमर्दकम् आम्रमाम्रातकं भव्यं कपित्थं करमर्दकम् वरं सौवर्चलं कृष्णं वरं सौवर्चलं कृष्णं बिडं सामुद्रमौद्भिदम् बिडं सामुद्रमौद्भिदम् रोमकम्पां सुजंशीसं रोमकम्पां सुजंशीसं शारश्च लवणो गणः क्षारश्च लवणो गणः वरं सौवर्चलं कृष्णं बिडं सामुद्रमौद्भिदम् वरं सौवर्चलं कृष्णं बिडं सामुद्रमौद्भिदम् रोमकम्पां सुजंशीसं क्षारश्च लवणो गणः रोमकम्पां सुजंशीसं क्षारश्च लवणो गणः वरं सौवर्चलं कृष्णं बिडं सामुद्रमौद्भिदम् रोमकम्पां सुजंशीसं क्षारश्च लवणो गणः वरं सौवर्चलं कृष्णं बिडं सामुद्रमौद्भिदम् रोमकम्पां सुजंशीसं क्षारश्च लवणो गणः तिक्तः पटोलीत्रायन्ती तिक्तः पटोलीत्रायन्ती बालकोशीरचन्दनम् बालकोशीरचन्दनम् भूनिम्बनिम्बकटुका भूनिम्बनिम्बकटुका तगरा गुरुवत्सकम् तगरा गुरुवत्सकम् तिक्तः पटोलीत्रायन्ती बालकोशीरचन्दनम् तिक्तः पटोलीत्रायन्ती बालकोशीरचन्दनम् भूनिम्बनिम्बकटुका तगरा गुरुवत्सकम् भूनिम्बनिम्बकटुका तगरा गुरुवत्सकम् तिक्तः पटोलीत्रायन्ती बालकोशीरचन्दनम् भूनिम्बनिम्बकटुका तगरा गुरुवत्सकम् तिक्तः पटोलीत्रायन्ती बालकोशीरचन्दनम् भूनिम्बनिम्बकटुका तगरा गुरुवत्सकम् नक्तमालद्विरजनी नक्तमालद्विरजनी मुस्तमूर्वाटरूषकम् मुस्तमूर्वाटरूषकम् पाठापामार्गकांस्यायः पाठापामार्गकांस्यायः गुडूचीधन्वयासकम् गुडूचीधन्वयासकम् नक्तमालद्विरजनी मुस्तमूर्वाटरूषकम् नक्तमालद्विरजनी मुस्तमूर्वाटरूषकम् पाठापामार्गकांस्यायो गुडूचीधन्वयासकम् पाठापामार्गकांस्यायो गुडूचीधन्वयासकम् नक्तमालद्विरजनी मुस्तमूर्वाटरूषकम् पाठापामार्गकांस्यायो गुडूचीधन्वयासकम् नक्तमालद्विरजनी मुस्तमूर्वाटरूषकम् पाठापामार्गकांस्यायो गुडूचीधन्वयासकम् पञ्चमूलं महद्व्याघ्र्यौ पञ्चमूलं महद्व्याघ्र्यौ विशालातिविशावचा विशालातिविशावचा पञ्चमूलं महद्व्याघ्र्यौ विशालातिविशावचा पञ्चमूलं महद्व्याघ्र्यौ विशालातिविशावचा कटुको हिङ्गुमरिचक् कटुको हिङ्गुमरिचक् कृमिजित्पञ्चकोलकम् कृमिजित्पञ्चकोलकम् कुठेराद्या हरितकाः कुठेराद्या हरितकाः पित्तं मूत्रमरुष्करम् पित्तं मूत्रमरुष्करम् कटुको हिङ्गुमरिच कृमिजित्पञ्चकोलकम् कटुको हिङ्गुमरिच कृमिजित्पञ्चकोलकम् कुठेराद्या हरितकाः पित्तं मूत्रमरुष्करम् कुठेराद्या हरितकाः पित्तं मूत्रमरुष्करम्
कटुको हिङ्गुमरिचकृमिजित्पञ्चकोलकम् कुठेराद्या हरितकाः पित्तं मूत्रमरुष्करम् कटुको हिङ्गुमरिचकृमिजित्पञ्चकोलकम् कुठेराद्या हरितकाः पित्तं मूत्रमरुष्करम् वर्गः कषायः पथ्याक्षम् वर्गः कषायः पथ्याक्षम् शिरीषः खदिरो मधु शिरीषः खदिरो मधु कदम्बोदुम्बरम् मुक्ता कदम्बोदुम्बरम् मुक्ता प्रवालाञ्जनगैरिकम् प्रवालाञ्जनगैरिकम् वर्गः कषायः पथ्याक्षम् शिरीषः खदिरो मधु वर्गः कषायः पथ्याक्षम् शिरीषः खदिरो मधु कदम्बोदुम्बरम् मुक्ता प्रवालाञ्जनगैरिकम् कदम्बोदुम्बरम् मुक्ता प्रवालाञ्जनगैरिकम् वर्गः कषायः पथ्याक्षम् शिरीषः खदिरो मधु कदम्बोदुम्बरम् मुक्ता प्रवालाञ्जनगैरिकम् वर्गः कषायः पथ्याक्षम् शिरीषः खदिरो मधु कदम्बोदुम्बरम् मुक्ता प्रवालाञ्जनगैरिकम् बालम् कपित्थम् खर्जूरम् बालम् कपित्थम् खर्जूरम् विसपद्मोत्पलादि च विसपद्मोत्पलादि च बालम् कपित्थम् खर्जूरम् विसपद्मोत्पलादि च बालम् कपित्थम् खर्जूरम् विसपद्मोत्पलादि च मधुरम् श्लेष्मलम् प्रायः मधुरम् श्लेष्मलम् प्रायः जीर्णाच्छालियवादृते जीर्णाच्छालियवादृते मुद्गाद्गोधूमतः क्षौद्रात् मुद्गाद्गोधूमतः क्षौद्रात् सितायाजाङ्गलामिषात् सितायाजाङ्गलामिषात् मधुरम् श्लेष्मलम् प्रायो जीर्णाच्छालियवादृते मधुरम् श्लेष्मलम् प्रायो जीर्णाच्छालियवादृते मुद्गाद्गोधूमतः क्षौद्रात् सितायाजाङ्गलामिषात् मुद्गाद्गोधूमतः क्षौद्रात् सितायाजाङ्गलामिषात् मधुरम् श्लेष्मलम् प्रायो जीर्णाच्छालियवादृते मुद्गाद्गोधूमतः क्षौद्रात् सितायाजाङ्गलामिषात् मधुरम् श्लेष्मलम् प्रायो जीर्णाच्छालियवादृते मुद्गाद्गोधूमतः क्षौद्रात् सितायाजाङ्गलामिषात् प्रायोम्लम् पित्तजननम् प्रायोम्लम् पित्तजननम् दाडिमामलकादृते दाडिमामलकादृते अपथ्यम् लवणम् प्रायः अपथ्यम् लवणम् प्रायः चक्षुषोऽन्यत्र सैन्धवात् चक्षुषोऽन्यत्र सैन्धवात् प्रायोम्लम् पित्तजननम् दाडिमामलकादृते प्रायोम्लम् पित्तजननम् दाडिमामलकादृते अपथ्यम् लवणम् प्रायश्चक्षुषोऽन्यत्र सैन्धवात् अपथ्यम् लवणम् प्रायश्चक्षुषोऽन्यत्र सैन्धवात् प्रायोम्लम् पित्तजननम् दाडिमामलकादृते अपथ्यम् लवणम् प्रायश्चक्षुषोऽन्यत्र सैन्धवात् प्रायोम्लम् पित्तजननम् दाडिमामलकादृते अपथ्यम् लवणम् प्रायश्चक्षुषोऽन्यत्र सैन्धवात् तिक्तम् कटु च भूयिष्ठम् तिक्तम् कटु च भूयिष्ठम् अवृष्यम् वातकोपनम् अवृष्यम् वातकोपनम् ऋतेऽमृतापटोलीभ्याम् ऋतेऽमृतापटोलीभ्याम् शुण्ठीकृष्णारसोनतः शुण्ठीकृष्णारसोनतः तिक्तम् कटु च भूयिष्ठमवृष्यम् वातकोपनम् तिक्तम् कटु च भूयिष्ठमवृष्यम् वातकोपनम् ऋतेऽमृतापटोलीभ्याम् शुण्ठीकृष्णारसोनतः ऋतेऽमृतापटोलीभ्याम् शुण्ठीकृष्णारसोनतः तिक्तम् कटु च भूयिष्ठमवृष्यम् वातकोपनम् ऋतेऽमृतापटोलीभ्याम् शुण्ठीकृष्णारसोनतः तिक्तम् कटु च भूयिष्ठमवृष्यम् वातकोपनम् ऋतेऽमृतापटोलीभ्याम् शुण्ठीकृष्णारसोनतः कषायम् प्रायशः शीतम् कषायम् प्रायशः शीतम् स्तम्भनम् चाभयाम् विना स्तम्भनम् चाभयाम् विना
कषायं प्रायशः शीतं स्तम्भनं चाभयां विना कषायं प्रायशः शीतं स्तम्भनं चाभयां विना रसाः कट्वं ललवणाः रसाः कट्वं ललवणाः वीर्येणोष्णा यथोत्तरम् वीर्येणोष्णा यथोत्तरम् तिक्तः कषायो मधुरः तिक्तः कषायो मधुरः तद्वदेव च शीतलाः तद्वदेव च शीतलाः रसाः कट्वं ललवणा वीर्येणोष्णा यथोत्तरम् रसाः कट्वं ललवणा वीर्येणोष्णा यथोत्तरम् तिक्तः कषायो मधुरस्तद्वदेव च शीतलाः तिक्तः कषायो मधुरस्तद्वदेव च शीतलाः रसाः कट्वं ललवणा वीर्येणोष्णा यथोत्तरम् तिक्तः कषायो मधुरस्तद्वदेव च शीतलाः रसाः कट्वं ललवणा वीर्येणोष्णा यथोत्तरम् तिक्तः कषायो मधुरस्तद्वदेव च शीतलाः तिक्तः कटुः कषायश्च तिक्तः कटुः कषायश्च रूक्षा बद्धमलास्तथा रूक्षा बद्धमलास्तथा पट्वं लमधुरा स्निग्धाः कट्वं लमधुरा स्निग्धाः सृष्टविन्मूत्रमारुताः सृष्टविन्मूत्रमारुताः तिक्तः कटुः कषायश्च रूक्षा बद्धमलास्तथा तिक्तः कटुः कषायश्च रूक्षा बद्धमलास्तथा पट्वं लमधुरा स्निग्धा सृष्टविन्मूत्रमारुताः पट्वं लमधुरा स्निग्धा सृष्टविन्मूत्रमारुताः तिक्तः कटुः कषायश्च रूक्षा बद्धमलास्तथा पट्वं लमधुरा स्निग्धा सृष्टविन्मूत्रमारुताः तिक्तः कटुः कषायश्च रूक्षा बद्धमलास्तथा पट्वं लमधुरा स्निग्धा सृष्टविन्मूत्रमारुताः पटोः कषायस्तस्माच्च पटुः कषायस्तस्माच्च मधुरः परमं गुरुः मधुरः परमं गुरुः लघुरं लः कटुस्तस्मात् लघुरं लः कटुस्तस्मात् तस्मादपि च तिक्तकः तस्मादपि च तिक्तकः पटोः कषायस्तस्माच्च मधुरः परमं गुरुः पटोः कषायस्तस्माच्च मधुरः परमं गुरुः लघुरं लः कटुस्तस्मात् तस्मादपि च तिक्तकः लघुरं लः कटुस्तस्मात् तस्मादपि च तिक्तकः पटोः कषायस्तस्माच्च मधुरः परमं गुरुः लघुरं लः कटुस्तस्मात् तस्मादपि च तिक्तकः पटोः कषायस्तस्माच्च मधुरः परमं गुरुः लघुरं लः कटुस्तस्मात् तस्मादपि च तिक्तकः संयोगा सप्तपञ्चाशत् संयोगा सप्तपञ्चाशत् कल्पना तु त्रिषष्टिधा कल्पना तु त्रिषष्टिधा रसानां यौगिकत्वेन रसानां यौगिकत्वेन यथा स्थूलं विभज्यते यथा स्थूलं विभज्यते संयोगा सप्तपञ्चाशत् कल्पना तु त्रिषष्टिधा संयोगा सप्तपञ्चाशत् कल्पना तु त्रिषष्टिधा रसानां यौगिकत्वेन यथा स्थूलं विभज्यते रसानां यौगिकत्वेन यथा स्थूलं विभज्यते संयोगा सप्तपञ्चाशत् कल्पना तु त्रिषष्टिधा रसानां यौगिकत्वेन यथा स्थूलं विभज्यते संयोगा सप्तपञ्चाशत् कल्पना तु त्रिषष्टिधा रसानां यौगिकत्वेन यथा स्थूलं विभज्यते एकैकहीनास्तान् पञ्च एकैकहीनास्तान् पञ्च दशयान्ति रसाद्विके दशयान्ति रसाद्विके त्रिके स्वादुर्दशां लषट् त्रिके स्वादुर्दशां लषट् त्रीन् पटुस्तिक्त एककम् त्रीन् पटुस्तिक्त एककम् एकैकहीनास्तान् पञ्चदश यान्ति रसाद्विके एकैकहीनास्तान् पञ्चदश यान्ति रसाद्विके त्रिके स्वादुर्दशां लषट् त्रीन् पटुस्तिक्त एककम्
त्रिके स्वादुर्दशां लषट् त्रीन् पटुस्तिक्त एककम् एकैकहीनास्तान् पञ्चदश यान्ति रसाद्विके त्रिके स्वादुर्दशां लषट् त्रीन् पटुस्तिक्त एककम् एकैकहीनास्तान् पञ्चदश यान्ति रसाद्विके त्रिके स्वादुर्दशां लषट् त्रीन् पटुस्तिक्त एककम् चतुष्केषु दशस्वादुः चतुष्केषु दशस्वादुः चतुरोंलः पटुः सकृत् चतुरोंलः पटुः सकृत् पञ्चकेष्वेकमेवाम्लः पञ्चकेष्वेकमेवाम्लः मधुरः पञ्चसेवते मधुरः पञ्चसेवते चतुष्केषु दशस्वादुश्चतुरोंलः पटुः सकृत् चतुष्केषु दशस्वादुश्चतुरोंलः पटुः सकृत् पञ्चकेष्वेकमेवाम्लो मधुरः पञ्चसेवते पञ्चकेष्वेकमेवाम्लो मधुरः पञ्चसेवते चतुष्केषु दशस्वादुश्चतुरोंलः पटुः सकृत् पञ्चकेष्वेकमेवाम्लो मधुरः पञ्चसेवते चतुष्केषु दशस्वादुश्चतुरोंलः पटुः सकृत् पञ्चकेष्वेकमेवाम्लो मधुरः पञ्चसेवते द्रव्यमेकं षडास्वादम् द्रव्यमेकं षडास्वादम् असंयुक्ताश्च षड्रसाः असंयुक्ताश्च षड्रसाः द्रव्यमेकं षडास्वादमसंयुक्ताश्च षड्रसाः द्रव्यमेकं षडास्वादमसंयुक्ताश्च षड्रसाः षट्पञ्चकाश्च पृथग्रसा स्युः षट्पञ्चकाश्च पृथग्रसा स्युः चतुर्द्विकौ पञ्चदश प्रकारौ चतुर्द्विकौ पञ्चदश प्रकारौ भेदास्त्रिका विंशतिरेकमेव भेदास्त्रिका विंशतिरेकमेव द्रव्यं षडास्वादमिति त्रिषष्टिः द्रव्यं षडास्वादमिति त्रिषष्टिः षट्पञ्चकाश्च पृथग्रसा स्युश्चतुर्द्विकौ पञ्चदश प्रकारौ षट्पञ्चकाश्च पृथग्रसा स्युश्चतुर्द्विकौ पञ्चदश प्रकारौ भेदास्त्रिका विंशतिरेकमेव द्रव्यं षडास्वादमिति त्रिषष्टिः भेदास्त्रिका विंशतिरेकमेव द्रव्यं षडास्वादमिति त्रिषष्टिः षट्पञ्चकाश्च पृथग्रसा स्युश्चतुर्द्विकौ पञ्चदश प्रकारौ भेदास्त्रिका विंशतिरेकमेव द्रव्यं षडास्वादमिति त्रिषष्टिः षट्पञ्चकाश्च पृथग्रसा स्युश्चतुर्द्विकौ पञ्चदश प्रकारौ भेदास्त्रिका विंशतिरेकमेव द्रव्यं षडास्वादमिति त्रिषष्टिः तेरसानुरसतोरसभेदाः तेरसानुरसतोरसभेदाः तारतम्यपरिकल्पनया च तारतम्यपरिकल्पनया च सम्भवन्ति गणनां समतीता सम्भवन्ति गणनां समतीता दोषभेषजवशादुपयोज्याः दोषभेषजवशादुपयोज्याः तेरसानुरसतोरसभेदास्तारतम्यपरिकल्पनया च तेरसानुरसतोरसभेदास्तारतम्यपरिकल्पनया च सम्भवन्ति गणनां समतीता दोषभेषजवशादुपयोज्याः सम्भवन्ति गणनां समतीता दोषभेषजवशादुपयोज्याः तेरसानुरसतोरसभेदास्तारतम्यपरिकल्पनया च सम्भवन्ति गणनां समतीता दोषभेषजवशादुपयोज्याः तेरसानुरसतोरसभेदास्तारतम्यपरिकल्पनया च सम्भवन्ति गणनां समतीता दोषभेषजवशादुपयोज्याः इति श्रीवैद्यपतिसिंहगुप्तसूनुः श्रीमद्वाग्भटविरचितायाम् अष्टाङ्गहृदयसंहितायां सूत्रस्थाने रसभेदीयो नाम 10मोऽध्यायः।